Oh, Oh. kindly all of you mute yourself. Oh, वक्रतुंड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः सहनाववतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै ओम शांति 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 हरि ओम श्री गुरुभ्यो नमः हरि ओम we'll do each one of you will read the same two slokas of the chapter 15. We'll go revision that way. Is that okay? So that everybody will get to read. Total there are only 20 slokas. All of you will read the first two slokas. Mami will start. All of you will read the same two slokas, right? Start. Mami, நீங்க start பண்ணலாம். Unmute பண்ணிக்கோங்க. Kindly unmute. Yes. Om Shri Paramatmane Namaga Iti Panchadoshodhyayaga Purushottama Yogaga Shri Bhagavanuvacha Urdhvamulamadasyakam Asvattam Pragurakyayam Ahuravyayam. Praguravyayam Chandamsi Yasya Parnani Yastam Veda Savedavit Adastrodvam Prasritastasya Shakaga Guna Pravriddha Vishaya Pravalaga Adascha Mulanyanu Karmanubandini Manushya-loke. Very good. Next, Sudhaji. ओम श्री परमात्मने नमः। अथ पंचदशोऽध्यायः पुरुषोत्तम प्राप्ति योगः। श्री भगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवेत् अधश्चोर्ध्वं प्रसृतास्तस्य शाखाः गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। Very good. Next, Bhavani ji. Bhavani ji. ओम श्री परमात्मने नमः। अथ पंचदशोऽध्यायः पुरुषोत्तम प्राप्ति योगः। श्री भगवानुवाच ऊर्ध्वमूल मदः शाकम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्तस्य शाखाः गुणा प्रवृद्धा विषयप्रवालाः अधश्च मूल्यान् अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। Can you read that again? Adashchodram prasritastasya shakaha. Can you get the tune?
Yeah, I'll try. Yeah. अधश्चोर्ध्वं प्रसृतास्तस्य शाखाः गुणप्रवृद्धा विषयप्रवालाः अधश्च मूल्यान् Mulyan, अनुसन्ततानि Mulan, it is Mulan only, it is not Mulyan. Yadascha Mulanyanu अधश्च मूल्यान् Mulya, it is Mula. अधश्च मूलान्य अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके. Good. Next, Venkataramanji. ओम श्री परमात्मने नमः। अथ पंचदशोऽध्यायः। श्री भगवानुवाच ऊर्ध्वमूलमधःशाखम् अश्वत्थं बाहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अषड्दशोर्ध्वं प्रसृतास्तस्य शाखाः गुणप्रवृद्धा विषयप्रबालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके. Very good. Next, Sri Vidyaji. ओम श्री परमात्मने नमः। श्री भगवानुवाच ऊर्ध्वमूलं मतः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्तस्य शाखाः गुणप्रवृद्धाः विषयप्रवालाः Guna Pravriddha. Guna Pravriddha Vishaya Pravalaha. गुणप्रवृद्धा विषयप्रवालाः मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके. Good. Next, Krishna ji. ओम श्री परमात्मने नमः। अथ पंचदशोऽध्यायः। श्री भगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृता अधश्चोर्ध्वं प्रसृता तस्य शाखाः गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके. Good. Next, Vijay ji. ओम श्री परमात्मने नमः। अथ पंचदशोऽध्यायः। श्री भगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्तस्य शाखाः गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके. Oh, good. Very good. Next, Ravi ji, are you ready now? Yes, certainly. I'll try. Sure, you will get it. Don't worry. Om Shri Paramatmane Namaha. Atha Panchadashodhyayah. Shri Bhagavan Uvacha. Urdhamula Madhashakam. Ashwatham Prahuravyayam. Chandamsi Yatya Parnani. Yastham Veda Saveda Vit. Adashchordhvam prasrutastasya shakhaha गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्
नुसन्ततानि कर्णानुबन्धीनि मनुष्यलोके. Very good, done. Thanks for your patience. Yes, okay. Ramaji, next. श्री परमात्मने नमः। अथ पञ्चदशमोऽध्यायः। श्री भगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्रागुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवाला। अधश्च मूल्यानि That is reserved for both, Ramaji. Adhaschordvam prasrutastasya shakaha गुणवृद्धा विषयप्रवालाः। अधश्च मूल्याननुसन्ततानि कर्मानुबद्धीनि मनुष्यलोके। Next, Asha ji. We are doing chapter 15, first two slokas. Okay. Na rupamasyeh tato. Asha ji will read the first two only. First two, okay, sorry. Shri Bhagawanuvacha urdhvamulamadash shakham ashwattham prahuravyayam chandamsi yasya parnani yastam veda sa vedavit adashchodvam prasrutastasya shakah guna pravruddha vishaya pravala adascha mulyananusantataनि. It is not mulya. Adascha mulyananusantataनि karmanubandhini manushya-loke. Good. Next, Ayir ji. Om Shri Paramatmane Namaha. Atha Panchodashodhyayah Purushottama Prapti Yogaha. Shri Bhagawanuvacha Urdhvamulam Madashakam Ashwattham Prahuravyayam Chandamsi Yasya Parnani Yastam Veda sa Vedavit Adaschodvam Prasutastasya Shakah Guna Pravruddha Vishaya Pravala Adascha Mulanyanusantataani Karmanubandhini Manushya-loke. Very good. Next, Vanamala ji. Are you there? Yeah, I'm there. I'm here. Okay. अथ पञ्चदशोऽध्यायः श्री भगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्तस्य शाखाः गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके. Very good. Next, Mami, நீங்க next படிங்க 3 4. नरूपमस्येह ततोपलभ्यते नान्तो न चादिनी च सम्प्रतिष्ठा अश्वत्थमेनं Mami, correction. नान्तो न चादिर्न च सम्प्रतिष्ठा. नान्तो न चादिर्न च सम्प्रतिष्ठा. என்ன தப்பா இருந்து படிச்சேன்? चादिर्न बोला चादी चादी नान படிச்சல்ல இரு வரணும். ஓ चादी नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा. படிங்க அடுத்தது. ரெண்டு படிக்கணும் இல்லையா? 3 4 அன்மியூட் பண்ணிக்கோங்க. அன்மியூட் ततपदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः
तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी. Next, Sudhaji. न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसृता पुराणी. Very good. Next, Bhavani ji. न रूपमस्येह ततोपलभ्यते नान्तो न चार्धिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी. Next, Venkatraman ji. न रूपमस्येक तथोपलभ्यते नान्तो न साधिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव साध्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसृता पुराणी. Very good. Next, Sri Vidya ji. न रूपमस्येह ततोपलभ्यते न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा पदं परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी. Very good. Next, Krishna ji. न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसिता पुराणी. Very good. Next, Vijay ji. न रूपमस्येह ततोपलभ्यते नान्तो न चादिर्न सम्प्रतिष्ठा अश्वत्थ नान्तो न चादिर्न च सम्प्रतिष्ठा नान्तो न चादिर्न च सम्प्रतिष्ठा. Sorry, once more I'll read. नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी. Very good. Next, Asha ji. न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्
परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी. Very good. Next, Ayerji. न रूपमस्येह ततोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसुता पुराणी. Good. Ramaji. என்ன மறந்து போயிட்டேங்க போல் இருக்கு. இல்ல நீங்க கிரிட்ல மாறிட்டேல. அப்படியா? ஆமா நீங்க you come second ல. அது ஆக்சுவலி ஜெனரேட்டர்ல ரன் ஆயிட்டு இருக்கு. ரொம்ப இதுல வைப்ரேஷன் வருது. அதனால நான் வீடியோ மட்டும் ஆஃப் பண்ணேன். I didn't go out and come. Okay, but still okay. Then let Ramaji read and I'll call you next. Okay. Ramaji. न रूपमस्येह तथोपलभ्यते अन्तो न चादीर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूल असङ्गशस्त्रेण धृतेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी. Next, Raviji. I'll not switch on the video. There's some problem with the video. Okay, no, you go ahead. I can hear you. रूपमस्मेह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसृता पुराणी. Good. Next, Vanamalaji. न रूपमस्येह ततोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्कशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसृता पुराणी. Very good. Next, I think all of you have done this. Next, I think I'll go to Mami. Mami 5 and 6. निर्माणमोगाजितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञैः गच्छन्त्यमूढा पदमव्ययं तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांश. Mami ரெண்டு ஸ்லோகம் தான். நீங்க அந்த இது ஓ அது இந்திய நாட்டுல படிச்சிட்டீங்க. भासयते तद्भासयते सूर्यो न शशाङ्को நான் படிச்சு விடுறேன். न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम. Next, Sudhaji. निर्माणमोहाजितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः बन्धुकदुःखसंज्ञैः गच्छन्त्यमूढा पदमव्ययं तत् न तद्भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम. Good. Next, Bhavani ji.
निर्माणमोहाजित संकदो அப்படி படிங்க निर्माणमोहाजित संगदोषाः अध्यात्मनित्या विनिवृत्त कामाः द्वन्द्वैर्विमुक्तः सुख दुःख संगैः गच्छन्त्यमूढा पदमव्ययं तत् न तद्भासयते भासयते सूर्यः न तद्भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम. Good. Next, Venkataraman ji. निर्माणमोहाजितसङ्कदोषाः अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसञ्चैः गच्छन्त्यमूढा पदमव्ययं तत् न तद्भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम. Very good. Next, Sri Vidya ji. निर्माणमोहादिक्कितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसङ्गैः गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयते सूर्यः शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम. Very good. Next, Krishna ji. निर्माणमोहाजितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसङ्गैः गच्छन्त्यमूढा पदमव्ययं तत् न तद्भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम. Very good. Next, Vijay ji. निर्माणमोहाजितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसङ्गैः गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयते सूर्यः न भासयते न तद्भासयते न तद्भासयते सूर्यः न तद्भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम. Good. Next, Ramaji. निर्माणमोगाजितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैः गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम. Next, Manumala ji. निर्माणमोहाजितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसङ्गैः गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम. Next, Asha ji. निर्माणमोहाजितसङ्गदोषाः
आध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञैः गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम. Next, Ayyarji. निर्मानमोहाचितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैः गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निर्वर्तन्ते यद्गत्वा न निवर्तन्ते तद्धाम परमं मम. Next, Raviji. निर्मानमोहाजितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञैः गच्छन्त्यमूढा पदमव्ययं तत् न तद्भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम. Very good. Next, Mami. Next, 7 and 8. ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यश्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्. Very good. Next, Sudhaji. ममैवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्. Very good. Next, Bhavani ji. ममैवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्. Good. Next, Venkatraman ji. ममैवांशो जीवलोके जीवभूतसनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्. Good. Next, Sri Vidya ji. ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्. Very good. Next, Krishna ji. ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति
वायुर्गन्धानि वाशयात्. Very good. Next, Vijay ji. ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्. Very good. Next, Ramaji. ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति Grihitvaitani. Say it loud. Grihitvaitani. गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्. Good. Next, Vanamala ji. ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्. Good. Next, Asha ji. ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्. Very good. Next, Ayir ji. ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि निवाशयात्. Gandha nivashayat. Wow. वायुर्गन्धानि निवाशयात्. Good. Next, Ravi ji. ममैवांशो जीवलोके जीवभूतः सनातनः मम मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्. Very good. Next, Mami. श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं भापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं ரெண்டு தானே படிச்சேன் சுதாஜி மியூட் போட்டுக்கோங்க. स्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः. Very good. Next, Bhavani ji. श्रोत्रं चक्षुस्पर्शनं च
रसनं ग्रामेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः. Very good. Next, Venkatramanaji. श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः. Very good. Next, Srividyaji. श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते कामन्तं स्थितं वापि भुञ्जनं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः. Very good. Next, Krishnaji. श्रोतं चक्षुषस्पर्शनं च Sparshanam cha. Sparshanam. श्रोतं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः. Very good. Next, Vijayji. श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः. Very good. Next, Ramaji. श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुज्ञानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः. Next, Balaji. श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः. Ashaji. श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः. Good. Next, Ayarji. श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः. Raviji. श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते
उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः. Next, mommy. यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजः जगद्भासयतेऽखिलं यश्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्. Very good. Next, Sudhaji. Mommy, mute பண்ணிக்கோங்க. यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजः जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्. Good. Next, Bhavani ji. यत्तान्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यत्तन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजः जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्. Good. Next, Venkataraman ji. यदन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यदन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजः जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्. Very good. Next, Sri Vidya ji. यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजः जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्. Very good. Next, Krishna ji. यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानः कृतात्मानः यतन्तोऽप्य. Read it again. यतन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजः जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्. Good. Next, Vijay ji. यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजः जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्. Very good. Next, Ramaji.
यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजः जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्. Good. Next one, Malaji. यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजः जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्. Viddhimamakam. Viddhi. And the rendu the विद्धिमामकम्. Tejo Viddhimamakam. तत्तेजो विद्धि मामकम्. Good. Next, Asha ji. यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजः जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्. Okay, next, Iyer ji. यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजः जगद्भासयतेऽखिलं यश्चन्द्रमसि यच्छाग्नौ तत्तेजो विद्धि मामकम्. Good. Next, Ravi ji. यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजः जगद्भासयतेऽखिलं यच्छन्द्रमसि यच्छाग्नो तत्तेजो विद्धि मामकम्. Very good. Next, Mami. गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधी सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्. Very good. Next, Sudha ji. गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधी सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्. Next, Bhavani ji. गामाविश्या च भूतानि गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधिः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्. Next, Venkatramani. गामाविश्य च भूतानि धारयाम्यहमोजसा
पुष्पामि सौषधी सर्वाः Pushnami. सोमो भूत्वा रसात्मकः अहं Pushnami adu. Pushpami illa. पुष्णामि आया पुष्णामि सौषधी सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्. Good. Next, Srividya ji. गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधी सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्. Very good. Next, Krishna ji. गामाविश्य च भूतानि धारयाम्यहमोजसा। एक बार आप रिपीट कर दो। Yeah, read it. धारयाम्यहमोजसा। धारयाम्यहमोजसा. गामाविश्य च भूतानि धारयाम्यहमोजसा Good. पुष्णामि चोषधी सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्. Good. Next, Vijay ji. गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधी सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्. Very good. Next, Ramaji. कामाविश्य च भूतानि धाराम्यगमोजसा पुष्णामि धारयाम्यहमोजसा पुष्णामि चौषधिः सर्वाः सोमो भूता रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्. Very good. Next, Vanamala ji. गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधी सर्वाः Take little. सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्. Good. Next, Asha ji. Take water. गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधिः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्. Very good. Next, Iyer ji. गामाविश्य च भूतानि धारयाम्यहमोजसा
पुष्णामि चौषधी सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्. Good. Next, Ravi ji. गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधी सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्. Okay, we'll stop with this. We'll do the next class. We'll complete this revision and then go to chapter 16. Is that okay? Shall say the concluding prayers now. Mommy is always thumbs up. Om Purnamada Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnameva Vashishyate. Om Shanti Shanti Shanti. Hari Om Shri Gurubhyo Namaha. Hari Om. Dhanyavada sarvebhyah dhanyavada. ಧನ್ಯವಾದः ಮಹಾಜಿ. ಧನ್ಯವಾದ ಸರ್ವೇಭ್ಯಃ. Namaskar, ma'am. Thank you. ನಮಸ್ಕಾರ. Request Thank you. Vijay ji to upload the past video. ಧನ್ಯವಾದ today. ಅಜ್ಜಿ. Yeah, Vijay ji. ನಮಸ್ತೆ ಭಗಿನಿ. Yeah, bye, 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 Krishna ji, bye.